उपलब्धानि तत्र च प्रायः शबरभाष्यमेव अस्माकम् अद्यत्वे उपलभ्यमानेषु शबरस्वामीकृतं भाष्यमेव मीमांसासूत्रस्य प्राचीनं भाष्यम् उपलभ्यते. शबरस्वामिनः पूर्वस्मिन्नपि काले तत्र बहवः व्याख्यातारः आसन् इति शबरभाष्यादेव अस्माभिः ज्ञातुं शक्यते. वृत्तिकारः वृत्तिकारः इति असकृत् उपादाय प्रायः सः वृत्तिकारः बोधायनः एव स्यात् इत्यपि आचार्यैः तत्र तत्त्वटीकायां स्पष्टं प्रतिपादितं. यतः शबरात् पूर्वः पूर्वतनकाले विद्यमानः कश्चन वृत्तिकारः इति प्रायः अयमेव इति. काचकृत्स्नीमीमांसा इति महाभाष्ये तत्र उदाहरणत्वेन क्वचित् तत्र एक द्वित्रस्तरेषु इदं वाक्यं प्रयुक्तं. तेन ज्ञायते काचकृत्स्नेन कृता मीमांसा इत्युक्तौ मीमांसाशास्त्रसूत्राणि. काचकृत्स्नः तत्र जैमिनेः आचार्यः, तत्र तस्यापि आचार्यः काचकृत्स्नः इति प्रसिद्धिः. अतः महाभाष्यकारे काले काचकृत्स्नीमीमांसा इति उक्तत्वात् काचकृत्स्नमीमांसा तत्काले प्रचारे आसीत्, तत् दृष्ट्वैव तस्य उदाहरणत्वेन एवं तत्र भाष्यकारैः प्रयोगः कृतः इति सर्वेपि मन्यन्ते, सर्वेपि अङ्गीकुर्वन्ति. अतः जैमिनेरपि प्राचीनकाले तत्र वर्तते इति.